ईशानो ढुंडिराजो गणपतिरखिलागौ घनाशो वरेण्यः देवानामग्रगण्यः सकलगुणनिधिर्योग्रपूजाधिकारी विद्याधीशो बलिष्ठः षडरिविदलनः सिद्धिबुद्धिप्रदाता जीवानां मुक्तिहेतुः जयतु भवहर श्री गुरु सौख्य सिंधुः विघ्नान् हन्तीति योऽसौ श्रुतिषु निगदितो विघ्नहेति प्रसिद्धः व्यक्तेवा व्यक्तरूपे प्रणववपुरयं ब्रह्मरूपस्वमात्रः यो व्यक्तो भक्तिहेतुर्निरवधिरमलो निर्गुणो निष्क्रियोऽपि भक्तानां मुक्तिहेतौ विदलमतिकृतं मायिकस्याद्वयः सह सर्पो रज्जुर्हियद्वन्न भुजग इति सा कथ्यते रज्जु सर्पे विश्वं ब्रह्मैव तद्वन्न च जगदिति तत्खल्विदं ब्रह्मवाक्ये सत्ता सामान्यरूपा कथितमपि च यो दृश्यरूपो न तादृक् दृश्यं यद्विघ्नः स्यात् तदपनयति यो बोधतो विघ्नहायम् सर्वं ब्रह्मस्वरूपं परमपरयुतं विश्वमाभाति यच्च चैतन्यस्याद्वयत्वाद्गदित इति च यो दृश्यरूपोऽप्यरूपः माया तत्सर्वकार्यं जडमिति कथितं यं विना भावमेति सर्वत्रावस्थितत्वात् तदनुभव इति स्यादनाद्यो द्वयः सह भात्यस्यानन्दरूपो सदसुखजडता रूपदृश्येऽस्ति यो वै नित्यो नित्याधिकानां भवति किल तथा चेतनश्चेतनानां सर्वस्मै तस्य मायाकृत सुखमिह यत्प्रार्थ्यते तद्गणेषु यस्तं सर्वाधिभूतं भजत जगति भूसारभूतं वरेण्यं नित्यं यन्निर्विकारं निरतिशयसुखं ब्रह्म तन्मत्स्वरूपं ज्ञात्वा विश्वातिभूतः सकलविदलयन् स्वार्चिषा स्वस्थ आसे माया तत्कार्यमेतत् प्रशति न मयि वा दृश्यते नाविरासीत् मायाया सर्वशक्तेः पर इति सततं यः स एवाद्वयोऽपि ब्रह्मानन्दकरोऽयमात्ममतिद श्रीडुण्डिराजस्तवः विघ्नागौ गगन प्रचण्ड पवन कामेव पञ्चाननः माया व्याकुलमत्त सर्प गरुडो मोहाटवीहौ यवाट् अज्ञानान्धनिवारणैकतरणीर्भेदाभि कुम्भोद्भवः इति श्रीविघ्नविनाशकस्तोत्रम् सम्पूर्णम्।